अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नारी शक्ति वन्दन सम्मेलनं सम्बोधयेत्। विभिन्न क्षेत्राणां प्रख्यातजनाः अथ उपलब्धि प्राप्तवत्यः महिलाः भवेयुः सम्मेलने सम्मिलिताः। पश्चिम बंगाल तमिलनाडु विधानसभा निर्वाचनेभ्यः प्रचारे सजवं सन्ति संलग्नानि राजनीतिकदलानि। मेरा बूथ सबसे मजबूत इति संवाद कार्यक्रमस्य अंतर्गतं प्रधानमन्त्री मोदी अद्य तमिलनाडु राज्यस्य भाजपा कार्यकर्तृभिः समं कुर्यात् संवादम्। प्रख्यात गायिकायाः आशा भोसले वर्यायाः अद्य सायं मुम्बई महानगरे विधास्यते राजकीय सम्मान पुरस्सरम् अन्तिम संस्कारः। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री अथ समाजस्य विभिन्न क्षेत्राणां गणमान्याः आशा भोसले वर्यायाः निधनम् अनुशोचितवन्तः। संयुक्त राज्य अमेरिका ईरान मध्ये असफल वार्तायाः अनन्तरं ट्रम्प इत्येतस्य स्ट्रेट ऑफ होर्मुज़ स्थले नियन्त्रण घोषणा। रूस देशस्य राष्ट्रपतिः पुतिन इत्येषः कथितवान् रूस देशः मध्यस्थतायै अस्ति सज्जः। हंगरी देशे निर्वाचनपरं बृहत्तमं परिवर्तनं। विपक्षे तिसा पार्टी इत्येतेन दलेन प्राप्तं बहुमतम्। 16 वर्षेभ्यः शासनरूढेन डिफेस इति दलेन प्राप्तः पराजयः। क्रीडावार्तायाम् एशिया कुश्ती चैंपियनशिप इत्येतस्यां प्रतियोगितायाः भारतस्य भव्यं प्रदर्शनं। स्वर्णपदकं समेत्य आहत्य 17 पदकानि विजित्य क्रीडकैः समाप्तं प्रतियोगितायां निजाभियानम्। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः विज्ञानभवने समायोक्ष्यमाणे नारीशक्ति वन्दन इति सम्मेलने सहभागितां स्वीकुर्यात्। तत्र हि प्रधानमन्त्री सम्मेलनं समाश्रित्य स्वकं सम्बोधनमपि प्रकाशयेत्। अवधातव्यमस्ति यत् कार्यक्रमे एतस्मिन् विभिन्नानां क्षेत्राणां प्रख्याताः महिलाः भागं स्वीकुर्युः इति। सम्मेलने प्रशासन, शिक्षा, विज्ञान, खेलोद्यमिता सदृशानां क्षेत्राणां महिला प्रतिनिधयः सम्मिलिताः भवेयुः। एतत् सम्मेलनं विकसित भारत एट 2047 इत्येतस्य दिशि महिलानां भूमिकायाम् आधृतं भवेत्। तमिलनाडु विधानसभा निर्वाचनस्य प्रचारार्थं सर्वाणि अपि दलानि द्रुतगत्या संलग्नानि तत्र प्रचाराय सन्ति। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य सायंकाले तमिलनाडु राज्यस्य भाजपा इत्येतस्य दलस्य कार्यकर्तृभिः साकं मेरा बूथ सबसे मजबूत इत्येतस्य संवादस्य अन्तर्गतं वार्तां कुर्यात्। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी तमिलनाडु राज्यस्य भाजपा दलस्य कार्यकर्तॄणां प्रशंसाम् अकरोत्। असौ स्वीये एक्स इत्याख्ये जनसञ्चारपटले लिखितवान् यत् एप्रिल मासस्य 13 दिनाङ्के सायंकाले मेरा बूथ सबसे मजबूत संवाद इत्येतस्य अन्तर्गतम् अहं कार्यकर्तृभिः साकं संवादं करिष्यामि इति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी पश्चिम बंगाल राज्यस्य सिलिगुडी इत्याख्ये स्थले जनसभां सम्बोधितवान्। कावाखाली इत्यत्र विशाल परिवर्तन संकल्प प्रचाराभियाने प्रधानमन्त्री नरेन्द्र मोदी दार्जिलिंग हिल्स जलपाईगुड़ी इत्यनयोः जनपदयोः भाजपा इत्येतत् दलस्य 13 संख्याकानां प्रत्याशिनां समर्थने नैर्वाचनिक प्रचारं कृतवान्। अत्रान्तरे प्रधानमन्त्री कथितवान् यत् सम्प्रति बंगालराज्ये टीएमसी इत्येतस्य दलस्य तुष्टीकरणस्य राजनीतिः नैव प्रचलिष्यते। प्रधानमन्त्री तावत् अग्रे कथितवान् यत् पश्चिम बंगाल राज्ये यदि भाजपा इत्येतस्य दलस्य शासनं भवेत् तर्हि महिलानां सुरक्षायाः प्रतिभूतिः भवेत् इति। एक गारंटी दी है। रैप केस हो,
अन्य अत्याचार हो, बीजेपी सरकार हर केस में न्याय दिलाकर रहेगा। हमारी बहनों बेटियों को पूरी सुरक्षा मिले, इसके लिए हर ब्लॉक में महिला थाने, महिला सहायता डेस्क बनाने की योजना है। बंगाल पुलिस में बेटियों की अधिक से अधिक भर्ती हो, ये काम भी बीजेपी सरकार करेगी। साथियों, टीएमसी ने मां, माटी, मानस तीनों से विश्वासघात किया है। पद्मविभूषणेन सम्मानिता 92-वर्षीया प्रख्यात पार्श्वगायिका आशा भोसले इत्येषा गतदिने निधनं गता। तदीयः पुत्रः आनंद भोसले इत्येषः तदीयां निधनसूचनां प्रकाशितवान्। तावत् आशा भोसले अर्थात् आशाताई इत्येतस्याः अन्तिमसंस्कारः अद्य सायं 4 वादने शिवाजी पार्क इत्यत्र श्मशानघट्टे पूर्णराजकीयसम्मानपुरस्सरं विधास्यते। सूचनानुगुणं स्वास्थ्य समस्या कारणेन असौ मुम्बई स्थिते चिकित्सालये गतदिने प्रवेशिता आसीत्, यत्र सा निधनं गता। संगीतजगति आशा भोसले वर्या अतीव प्रसिद्धा आसीत्, अतः तस्य निधनम् आलक्ष्य चलच्चित्रजगति शोकः प्रसृतः अस्ति। तावत् प्रख्यात पार्श्वगायिकायाः आशा भोसले वर्यायाः निधने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अथ प्रधानमन्त्री नरेन्द्र मोदी शोकम् अभिव्यक्तवन्तः। प्रधानमन्त्री स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र एकं छायाचित्रं प्रकाशयन् लिखितवान् यत् भारतस्य सर्वाधिकप्रतिष्ठितायाः सुमधुरध्वनिसंवलितायाः आशा भोसले वर्यायाः निधनेन अत्यन्तं दुःखितः अस्मि। दशकानि यावत् प्रसृतेन तदीयासाधारण संगीतेन अस्माकं सांस्कृतिकरिक्थं समृद्धं कृतम्, अथ जगति अनेकहृदयाः स्पर्शिताः। तदीयाः भावपूर्णध्वनिः स्यात् जीवन्तरचना वा, तदीया ध्वनिः एका शाश्वत ज्योतिः आसीत्। तया सह व्यतीतं कालम् अहं सदैव स्मरिष्यामि। तदीयपरिवारं, प्रशंसकान् अथ सङ्गीतप्रेमिणः प्रति मदीयाः शोकसंवेदनाः। असौ वंशक्रमान् प्रेरयिष्यति अथ तदीयानि गीतानि सदैव जनजीवने गुञ्जायमानानि भविष्यन्ति। प्रधानमंत्री नरेन्द्र मोदी लोकसभायाम् अथ राज्यसभायां सर्वेषां दलानां सर्वान् नेतॄन् पत्रं विलिख्य नारीशक्तिवन्दनाधिनियमे चर्चां विधातुं तान् समाहूतवान्, अथ एतस्य अधिनियमस्य त्वरितमेव क्रियान्वयनार्थमपि आग्रहं कृतवान्। असौ संसूचितवान् यत् एप्रिल मासस्य 16 दिनाङ्के संसदि एतस्मिन् ऐतिहासिके विषये विशेषरूपेण चर्चा भविष्यति। एषा जायमाना चर्चा लोकतन्त्रस्य इतोपि प्रबलीकरणार्थं महत्वपूर्ण अवसरत्वेन अपि गण्यते। प्रधानमन्त्री पत्रे लिखितवान् यत् महिलानां संवर्धमाना सहभागिता देशस्य विकासाय अत्यावश्यकी अस्ति। आगामि 29-2000 लोकसभायाः अथ विधानसभायाः निर्वाचनेषु महिलाभ्यः आरक्षणस्य लाभः मिलेत् इत्यस्ति प्रशासनस्य लक्ष्यम्। विज्ञान प्रौद्योगिकी क्षेत्रयोः आदिवासी समुदायाय नवीनान् अवसरान्, आकांक्षाः अथ मार्गान् प्रस्तोतुं ट्रांसफॉर्मेटिंग ट्राइबल इंडिया थ्रू टेक्नोलॉजी एंड साइंस इत्याख्यः कार्यक्रमः दिल्ल्याः भारतमण्डपम् इत्याख्ये स्थले आयोजितं गतः। एतस्मिन् कार्यक्रमे उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अथ विज्ञान प्रौद्योगिकी मंत्री डॉक्टर जितेन्द्र सिंहः मुख्यातिथित्वेन सम्मिलितौ अभवताम्। अत्रावसरे उपराष्ट्रपतिः अकथयत् यत् आदिवासी समुदायाः न केवलं भारतस्य विकासयात्रायां सम्मिलिताः सन्ति, प्रत्युत ते राष्ट्रनिर्माणस्य केन्द्रे अपि संस्थापिताः सन्ति। मध्यप्रदेशस्य रायसेन नगरे समायोजिते उन्नत कृषि मेलकावधौ केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः दिव्यांगजनेभ्यः त्रिचक्रिका यानं वितीर्णवान्। अस्मिन् अवसरे प्रभूतसंख्यायां कृषकाः, स्थानीय नागरिकाः, जनप्रतिनिधयः च सम्मिलिताः अभवन्।
कार्यक्रमं सम्बोधयन् शिवराज सिंह चौहानः उक्तवान् यत् दिव्यांगजनानां सेवाः केवलं सामाजिकं दायित्वं नास्ति, प्रत्युत समुचितेषु अर्थेषु ईश्वरस्य सेवा अस्ति इति। विदेशवार्तायां संयुक्तराज्यामेरिकादेशे भारतस्य राजदूतः विनय क्वात्रा इत्यसौ न्यूयॉर्क नगरे भारतीय प्रवासी समुदायेन अथ विभिन्नैः सामुदायिक नेतृभिः समं मेलनम् अकरोत्। मेलनावधौ राजदूतः क्वात्रा इत्येषः व्यापार प्रविधि जनसम्पर्कादिषु क्षेत्रेषु तीव्रगत्या संवर्धमानायां भारत संयुक्तराज्यामेरिकादेशयोः मिथः समङ्कितायां सहभागितायां विस्तारपूर्वकं चर्चां साधितवान्। अत्रावधौ असौ भारते जायमानानि महनीयानि संशोधनानि अपि रेखाङ्कितवान्। एतेन साकमेव असौ भारतीय समुदायस्य एकीकरणार्थं निर्मितान् फेडरेशन ऑफ इंडियन एसोसिएशन इत्याख्यस्य प्रयासान् अपि सविशेषम् आभारम् अभिव्यक्तवान्। इस्राएल देशः लेबनान इत्यत्र हिजबुल्लाह समूहस्य आलक्ष्य निरन्तरम् आक्रमणानि करोति। एतस्मिन् सैन्यकार्यजाते इस्राएल देशस्य सेना दक्षिणवर्तिनः लेबनन इत्येतस्य जोया इत्यत्र स्थले एकं प्रक्षेप्यास्त्रकं ध्वस्तम्। तावत् IDF इत्येतस्य इस्राएल रक्षाबलस्य कथनमस्ति यत् तत्रत्यं प्रक्षेप्यास्त्रकम् इस्राएल देशं प्रति प्रहरणाय सन्नद्धमासीत्, यस्य प्रवर्तनात् प्रागेव अस्माभिः ध्वस्तम्। अथ सामाजिके सञ्चारपटले X इत्यत्र एतस्य दृश्यश्रव्यमपि प्रकाशितम्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ कथितवान् यत् संयुक्तराज्यामेरिका ईरान देशयोः मध्ये असफलवार्तायाः अनन्तरं संयुक्तराज्यामेरिकीय नौसेना होर्मुज़ जलडमरू मध्ये इत्याख्ये स्थले जलपोतानां प्रवेशम् अथ निष्कासनं रोद्धुं तात्कालिकरूपेण नियन्त्रणपरां घोषणा तत्र कृता अस्ति। तावत् रूस देशस्य राष्ट्रपतिः पुतिन इत्येषः कथितवान् यत् रूस देशः एतस्मिन् सन्दर्भे मध्यस्थतायै सन्नद्धः अस्ति। भारतीय संस्कृतेः महत्वपूर्णा श्री अमरनाथ यात्रा ऐषमः जुलाई मासस्य 3 दिनाङ्कतः समारप्स्यते। रक्षाबन्धन पर्व यावत् अर्थात् ऑगस्ट मासस्य 28 दिनाङ्कं यावत् आयोजयिष्यमाणा एषा यात्रा आहत्य 57 दिनानि यावत् प्रवर्तयिष्यते। एतस्मिन् सम्बन्धे जम्मूकश्मीरस्य उपराज्यपालः उक्तवान् यत् भगवतः शिवस्य आशीर्वादं प्राप्तं प्रथमा पूजा ज्येष्ठ मासस्य पूर्णिमायां तिथौ अर्थात् जून मासस्य 29 दिनाङ्के अनुष्ठिता स्यात्। यात्रामुद्दिश्य पूर्वपञ्जीकरणम् एप्रिल मासस्य 15 दिनाङ्के अन्तर्जालमाध्यमेन अथ साक्षात् उपेत्य माध्यमद्वयेन अपि भवितुम् अर्हति। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।